या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसारपरमाम् आद्याय जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् येनाक्षरसमाम्नाय मदिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेषां पुनः स्वागतं करोमि। वयम् अच् सन्धेः अध्ययनं कुर्मः। एतावत्पर्यन्तं वयं यणसन्धिः, यान्तावान्तादेशसन्धिः, पूर्वरूपसन्धिः, गुणसन्धिः, सवर्णदीर्घसन्धिः तथा वृद्धिसन्धेः अभ्यासं कृतवन्तः। गतवर्गे वृद्धिसन्धेः अभ्यासं विशेषनियमः यदा सम्पूर्णा न जाताः अनेन वृद्धिसन्धेः पुनः एकवारं अध्ययनं प्रारभामहे। कदा वृद्धिसन्धिः भवति? अवर्णात् एचि परे, अवर्णात् एचि परे। वृद्धिरेचि भवन्तः सर्वे जानन्ति खलु। वृद्धिः एचि। किं नाम वृद्धिः इत्युक्ते वदतु, किं नाम वृद्धिः? आकार ऐकार औकार वृद्धि सूत्रं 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 सूत्रम् ஒரு நிமிஷம் प्रथमं सूत्रमेव। वृद्धि आदैच वृद्धि आदैच वृद्धिः आत् ऐच् इति वृद्धिः रादैच् इति आत् ऐ एंड औ इति वृद्धिसंज्ञक वर्णाः सन्ति। वृद्धिः एचि। इदानीं वृद्धिः अस्मिन् प्रथमा विभक्तौ अस्ति। वृद्धिः एचि सप्तमी विभक्तौ। तर्हि किं ज्ञास्यामः अस्मात्? यदा एचि आगच्छति, एच् वर्णः अस्ति परे, तथा वृद्धिः आदेशः भवति। कस्य वृद्धिः आदेशः भवति? I and O. कस्य आदेशः भवति? ओ आ यदा अवर्णात् परे वर्णात् परे परवर्ण ए और ऐ अथवा अथवा ओ आवर्ण परे परवर्ण ओ और औ अस्ति चेत ऐ और ओ औ ऐ और औ आदेशः भवति। यदा अवर्णात् परे यदा एच् वर्णः, एच् इत्युक्ते ए ओ ऐ औ चतुर्वर्णाः, चतुष्टयम्। तेषां किम् आदेशः भवति? आ, ऐ, औ
इति आदेशः भवति। साधारणरीत्या यदा इकारः एकारः आगच्छति तर्हि ऐकारः एव आदेशः भवति एचि मध्ये, परन्तु यदा ऋकार आगच्छति तर्हि आर् इति आर् आगच्छति। अनेन आकार इति वृद्धिसंज्ञकवर्णः अपि अस्ति। वयं पश्यामः, एकनिमिषम्। पीछे का कर रहा है ना, चालू है ना, उसका खालच्या काढायला लावलं की चालू होईल ना. दृश्यते वा? आम महोदय. महोदय। आं महोदय, दृश्यते। नमस्ते महोदय। नमस्ते नमस्ते महोदय. नमस्ते नमस्ते, स्वागतं सर्वेषाम्। महोदय। अत्र आला इकडे. अत्र समर्थकोऽस्मि। समर्थकोः मया कृतम्। बरं का? समर्थ एव समर्थ अस्ति। आणून दे मोबाईल. सुजाता मैडम। अस्तु, तर्हि वृद्धिसन्धिः सूत्रमस्ति वृद्धिरेचि 6188। पदच्छेद कुर्मः। वृद्धिः प्रथमा विभक्तौ एकवचन वृद्धिः। यदा प्रथमा विभक्तौ कोऽपि शब्दः अस्ति सः आदेशः स्यात्। साधारणरीत्या आदेशः एव भवति। उपदेशः, आदेशः, संज्ञा, ये प्रथमा विभक्तौ भवति। कस्य स्थाने आदेशः करणीयः? वयं किं करणीयम् इति वयं ज्ञातवन्तः। वृद्धिः करणीयं। वृद्धिः करणीया। कदा करणीया? एचि परे। तर्हि कस्य स्थाने करणीयम् इत्यस्मः। षष्ठीस्थाने योगा। परन्तु अत्र वयं जानीमः खलु, अत्र पूर्वपरयोः स्थाने एकवर्णः एकादेशः भवति खलु। तर्हि पूर्वपरयोः इत्यस्य अनुवृत्तिः अस्ति। पूर्वपरयोः एकः इत्यस्य अपि अनुवृत्तिः अस्ति। आत् गुणः इत्यस्मात् आत् इत्यस्य अपि अनुवृत्तिः अस्ति। तर्हि अवर्णात्, आत् इत्युक्ते पञ्चमी, अवर्णात् यदा एच् वर्णः भवति तर्हि वृद्धिरादेश भवति। संहितायाम् एकः पूर्वपरयोः षष्ठी द्विवचन एतयोः स्थाने वृद्धिरादेशः भवति। आत् पूर्वनिमित्तं पञ्चमी अस्ति, एचि परनिमित्तं सप्तमी अस्ति। अवर्णात् एच् वर्णे परे संहितायां पूर्वपरयोः एक वृद्धिरादेशः भवति। अयं गुणसन्धेः अपवादः। साधारणरीत्या केन कारणेन अपवादः? इक् वयं वदामः खलु। अवर्णात् इक् अस्ति, इक् वर्णे परे गुण भवति। परन्तु यदा गुण इति सूत्रं क्रियते, आद्गुणः, तस्मिन् एचि इति इकि इत्यस्य अनुवृत्तिः नास्ति, अचि इत्यस्य अनुवृत्तिः अस्ति। अचि अच् वर्णपरे। तर्हि अयमपि अस्य अपवादः, गुणापवादः अस्ति। यदा एच् वर्णः आगच्छति तर्हि गुण न भवति, वृद्धिः भवति। अवर्णात् इक् वर्णे परे गुण भवति, अवर्णात् एच् वर्णे परे वृद्धि भवति। ये सामान्य नियमः, उत्सर्गसूत्रम्।
अत्र पश्यन्तु, अवर्ण अस्ति। अवर्णः इत्युक्ते अकारो अपि भवेत्, आकार अपि भवेत् खलु। अनन्तरं तस्य योगः एकारः अथवा ऐकारः। स्थाने अन्तरतमः इति सूत्रेण एकारः ऐकारस्य समानरीत्या स्थानं क्रियते। पूर्वपरयोः स्थाने एकः एकः वृद्धि ऐ इति आदेशः भवति। कण्ठतालुः अवर्णात् कण्ठः उद्गमस्थानः अस्ति। यदि ईकारस्य एकारस्य तालु कण्ठतालुः अस्ति तर्हि उभयोः समानत्वं कृत्वा कण्ठतालुतः यद् वर्णः उद्भवति स एव वृद्धि आदेशः क्रियते। So both ekara and aikara are originating from kantha talu, and similarly kantha being common denominator for both avarna and a and I varna. So being a vruddhi, we are giving as an I adesha. For avarnat ekare aikare pare. उदाहरणं स्वीकुर्मः, एक अधिकम् एक। अत्र ककारे परे अकार अस्ति, तस्मात् अनन्तरम् एकारः अस्ति। तर्हि अनयोः पूर्वपरयोः एकवृद्धिरादेशः भवति, स ऐकारः इति। एकैकः एकैकः इति। पुनः देव अधिकम् ऐश्वर्यम्। अत्र वकारोत्तर अकारः अस्ति, परवर्णः अस्ति ऐकारः। अनयोः स्थाने ऐकारः इति एकादेशः क्रियते। तर्हि देवैश्वर्यम्। सीता अधिकम् एषा, सीतैषा। मधु भगिनी कृपया मा लिखतु स्क्रीन् मध्ये। पुनः एकवारं शेर् करोमि वा? न आवश्यकं महोदय। When you are नास्ति। putting, when you are uploading, then you can correct it. Because someone has touched the screen, that's why the lines are. Okay. दृश्यते। पुनः सीता अधिकम् ऐश्वर्यम्, सीतैश्वर्यम्। अत्र आकारः अस्ति, पुनः ऐकारः अस्ति। अनयोः संहितायां पूर्वपरयोः एकः ऐकारः आदेशः। आ प्लस ऐ इक्वल टू ऐ। दिस इज अ सामान्य वृद्धि सूत्रम्। ओके, एतस्मिन् शंका अस्ति वा कापि? नास्ति महोदय। अस्तु। अवर्ण अधिकम् ओकारः अथवा औकारः। अत्र समानरीत्या कण्ठः अस्ति अवर्णस्य उद्गमस्थान, ओकार ओकारो कण्ठोष्ठम् इति। अनः अनेन कॉमन डिनोमिनेटर इति कण्ठोष्ठ इति औकारः एव विधीयते। जल अधिकम् ओघः, जलौघः। जल अधिकम् ओघः, ओघः इत्युक्ते प्रवाहः, जलौघः। वन अधिकम् ओषधिः, वनौषधिः। गंगा अधिकम् ओघः, गंगौघः। गंगा अधिकम् औचित्यम्, गंगौचित्यम्। अस्तु। अत्र अकार ओकारयोः
एक औकारः आदेशः। अकार ओकारयोः औकारः आदेशः। आकार ओकारयोः एक औकार आदेशः। समानरीत्या आकार औकारयोः एक औकार आदेशः। अत्र पश्यतु अवर्णात् प्लस एच् वर्ण आगच्छति चेत् वृद्धि एकः आदेशः भवति। पूर्ववर्ण अकार वा आकारो वा परवर्ण यदा एकार अथवा ऐकार भवति चेत् वृद्धि ऐकार आदेशः भवति। अवर्ण और आ परवर्ण एकार अथवा ऐकार, then वृद्धि आदेश will be ऐकार. Similarly, पूर्ववर्ण अकार अथवा आकार, परवर्ण ओकार अथवा औकारः, वृद्धिरादेशः औकारः. अवगच्छन्ति वा कृष्णप्रिया भगिनी? अस्तु, आं महोदय, नमस्ते। नमस्ते। ये शक्ष्यन्ति ते कृपया वीडियो उद्घाटयन्तु, तर्हि अहं द्रष्टुं शक्नोमि के अवगन्तुं शक्नुवन्ति अथवा के न अवगन्तुं शक्ष्यन्ति, यदा यावत् शक्यन्ते। अस्य अत्र वयम् एकः उदाहरणं स्वीकुर्मः, कथं रूपस्य परिवर्तनं भवति इति। तस्य अधिकम् एषः, तस्यैषः। अत्र आनुपूर्वीं कुर्मः। आदौ वर्णस्य विभजनं, तकार अकार सकार यकार, अनन्तरम् अकार, अनन्तरम् एकार, अनन्तरं षकार, अकार, अनन्तरं विसर्गः. So this is how we do the Anupurvi. We are breaking down a particular word by varna. Each and every letter is separated so that we can come to a conclusion which varna to change. Atra akara asti, tasmad anantaram ekarah asti. अनयोः स्थाने एकः वृद्धि आदेशः भवति, ऐकारः. So I am not changing akara and ekara. Both are replaced. Both are replaced by a new varna, aikarah. Tasyaishah. Tasyaishah. I have changed akara, I have changed ekara, and I have put aikara in their place. Both the purva varna and paravarna are getting replaced by one varna, aikara. अत्र पूर्व परयोः अकार एकारयोः स्थाने एकः वृद्धि एकारः ऐकारः आदेशः. अन्यानि उदाहरणानि वयं पश्यामः. प्रथम अधिकम् एकवचनं, प्रथम अधिकम् एकवचनं. मैथिली भगिनी वदति वा? आम् आम् महोदय। प्रथम तत्र मकार अधिकम् अकार पूर्वस्थाने, पर वर्णस्य आदि अक्षरम् एकारः. सो प्रथमैकवचनम् उत्तमम्, आदेशः. उत्तमम्. अत्र यदा प्रथमा अधिकम् एकवचनम् अस्ति तर्हि किं भवति? तदपि प्रथमैकवचनम् एव भवति. उत्तमम्. अत्र रमा अधिकम् ऐक्यं. पद्मावली भगिनी. रमा आकारः योज प्लस ऐकारः रमैक्यं. रमैक्यम्. उत्तमम्. कृष्ण अधिकम् औत्कण्ठ्यम्. उमा एच महोदय. कृष्ण अधिकम् औत्कण्ठ्यम्. उमा एच महोदय.
अका अ- आकारस्य औकारः कृष्णौत्कण्ठम् औत्कण्ठ्यम् उत्तमम्। इदानीं पद्मावती भगिनी आस्क 5। Yes, sir. कृपया नाम परिवर्तनं करोतु Yeah, कृपया। that is also, I too don't know. Suddenly it comes like this. I have to ask my son something this fellow is doing in math. शूर्पणखा अधिकम् एव Yeah, अधिकम् एका। अधिकम् एका. ओके, शूर्पणखा आकारः अस्ति, सो नेक्स्ट एकारम् अस्ति, सो शूर्पणकैव, then va plus again a plus a asti, so shurpanakai shurpanakai vaika. उत्तमं। शूर्पणखैवैका। पश्यन्तु इदानीं सन्धिं कुर्मः। गृह अधिकम् ओषधिः। वेङ्कटरामन् महोदय, गृह अधिकम् ओषधिः। गृहौषधिः। गृहौषधिः उत्तमं। कृष्ण अधिकम् औचित्यम्। कृष्णप्रिया महोदय। आं महोदय, कृष्ण अधिकम् औचित्यं कृष्णौचित्यम्। उत्तमं। सुजाता भगिनी। देव अधिकम् ऐश्वर्यम्। देव अधिक ऐश्वर्यं देवैश्वर्यं। देवैश्वर्यम् उत्तमं। मया अधिकम् एव अधिकम् एते। समर्थ। महोदय, मया मयैवैते। पुनः एकवारं। मयैवैते। वयै न, पुनः एकवारं ध्यानेन। मयैवैते। मयैवैते उत्तमं। मयैवैते। धन्यवादः। छायाजी भवती अपि प्रयत्नं करोतु। महा अधिकम् औदार्य अधिकम् एकनिष्ठः। महोदार्यैकनिष्ठः। महोदार्यैकनिष्ठः उत्तमं। कृष्ण अधिकम् ऐकत्वम्। काम् आह्वयामि? मैथिली भगिनी भवती एव वदतु। कृष्ण अधिक महोदय, ये वीडियो न उद्घाटयन्ति तां न अहम् आह्वयामि। उद्घाटयामि। I don't know. तर्हि It's not ज्ञानम्बाल् sure. चलि ज्ञानम्बाल् महोदय। कृष्ण अधिकम् ऐकत्वं भवती एव वदतु। कृष्णैकत्वं। कृष्णैकत्वं। कृष्णैकत्वम् उत्तमं। कृष्णैकत्वम् उत्तमं। कार्तिकेय महोदय। अद्य अधिकम् एव। अद्यैव। अद्यैव उत्तमम्। एस् लक्ष्मी महोदय। न अधिकम् एव। एस् लक्ष्मी महोदय। नैव महोदय। अस्तु। भवत्याः नैव। मुखारविन्द न दृश्यते किञ्चित् इदानीं नैव। नैव। तत्र अधिकम् एव। तत्रैव। तत्रैव उत्तमम्। अन्यान् आह्वयितुम् इच्छामि। मा अधिकम् एवं। सुधा भगिनी। मा अधिकम् एवम्। एवं। मा अधिकम् एवं एवं मैवं। मैवम् उत्तमम्। इदानीं धन्यवादः। कृष्णप्रिया भगिनी। यदा अधिकम् एव। यदैव महोदय। यदैव उत्तमम्। यदैव। राष्ट्र अधिकम् ऐक्यम्। कार्तिकेय महोदय। महोदय, राष्ट्र अधिकम् ऐक्यम्। राष्ट्रैक्यं महोदय, राष्ट्रैक्यं। राष्ट्रैक्यम् उत्तमम्। भोग अधिकम् ऐश्वर्यम्। अहं वदामि। हा वदतु। भोगैश्वर्यं। भोगैश्वर्यम् उत्तमम्। अस्मिन्
संधिम् अभिज्ञाय विभजत। नैव तस्य कृतेनार्थः न कृतेनेह कश्चन। प्रथमं प्राजक्ता महोदय, प्रथमस्य पंक्तेः संधि विभजत। नै अन्म्यूट् भवतु। नैव न एव तस्य कृते तस्य कृते न न अधिकम् अर्थ एव नैव वृद्धिसन्धि। वृद्धिसन्धि इदानीं तस्य कृते तस्य कृते अनयोः मध्ये संधि नास्ति। नास्ति इदानीं कृतेनार्थ वदतु इदानीं। कृतेनार्थ मध्ये मध्ये कृते न अर्थः। पुनः एकवारं। कृते तस्य कृते न अत्र कृते इति नास्ति, कृतेन कृते अर्थः। कृतेन कृतेन अर्थः न अर्थः। कृतेन अर्थः। अर्थः सवर्णदीर्घसन्धि। उत्तमं। ना पुनः कृतेने ना न अकृते न इह इह न अकृते न अकृतेन मध्ये सवर्णदीर्घ कृतेन इह नेह मध्ये गुणसन्धि। उत्तमं। कश्चन कश्चन आवश्यकता नास्ति। विसर्गसन्धि विसर्गस्थ विसर्गसन्धि। सकार। सत्वम् उत्तमं। स्वागतं पल्लवी भगिनी। भागं वहति वा? आम् महोदय। भोगैश्वर्यप्रसक्तानां तया प्रहतचेतसाम्। आम् भोग ऐश्वर्य प्रसक्तानां भोग अधिक ऐश्वर्य वृद्धिसन्धि भोग ऐश्वर्य प्रसक्तानां तया अपरुत चेतसां तया अपरुत अत्र सवर्णदीर्घसन्धि। उत्तमम्। अत्रापि सन्धिः अस्ति, जानाति खलु? आम् मोनुस्वारः मोनुस्वार इति तु सूत्रं, सन्धि नाम प्रसक्तानां अनुस्वारसन्धि क्षम्यताम्। अनुस्वारसन्धि। उत्तमम्। इदानीं सन्धिं विभजत। ब्रेक डाउन ऑफ द सन्धि वर्ड। देवैश्वर्यं। प्राजक्ता महोदय। एव अधिकम् ऐश्वर्यम्। उत्तमम्। सुधा भगिनी, द्वितीयैकवचनं। द्वितीय एकवचनं। द्वितीय एकवचनम् अथवा द्वितीया एकवचनं, द्वितीय एकवचनं। उभौ अपि साधु। आमां धन्यवादः। दिव्यौषधं। पद्मावती भगिनी। दिव्य औषधं दिव्य औषधम्। उत्तमं। कृष्णौत्कण्ठ्यम्। उमा एच महोदय। कृष्णौत्कण्ठ्यम्। कृष्ण अधिक उत्कण्ठम्। न, उत्कण्ठं नास्ति। औ प्लस ओ ओनली ना गुणमिल्ला पन्ना। कृष्ण औत्कण्ठ्यम्। औत्कण्ठ्यम्। कृष्ण औत्कण्ठ्यम्। महोदय। इदानीं एस् लक्ष्मी महोदय। तथैव। तथा प्लस एव तथा प्लस एव। एव यदा तथैव यदि संधि शब्द आसीत् तर्हि किं भवति? तथैव। तथा प्लस इव इव गुणसन्धि। लक्ष्मी भगिनीं पृष्टवान्। अस्तु, सर्वे मिलित्वा Which one, Mahodaya? उत्तरं ददति। Which one? No, तत्रैव I was just asking, तथैव इति शब्दः अस्ति। भवती सत्यमेव उक्तवती, तथा अधिकम् एव। तथा परन्तु अधिकम् एव यदा शब्दः तथैव इति स्यात्, तथैव
तर्हि तस्य विभजनं आकारम् आल्सो भवति तथैव तथैव इत्युक्ते इव तथा प्लस् इव तथा प्लस इव तथैव इव का संधि गुणसन्धि गुणसंधि उत्तमं परमौचित्यं ज्ञानंबाल महोदय परम औचित्यम परम औचित्यं हाँ। उर्मी महोदय दृष्ट्वैतत् उर्मी अनम्यूट भवतु आदौ दृष्ट्वा एतत् पुनः एकवारं दृष्ट्वा एतत् दृष्ट्वा इति शब्दः अस्ति वा प्रयासं करोतु पुनः एकवारं वयं पश्यामः दृष्ट्वै पश्यामः अधिकं दृशिर् दृश् धातोः क्त्वा प्रत्यय किं भवति दृश् धातोः क्त्वा प्रत्यय वयं पश्यामः खलु दृष्ट्वा न पद्मावती भगिनी पश्य नहीं दृष्ट दृष्ट धातु दृश् धातु को क्त्वा प्रत्यय लगाते हैं तो क्या रूप बनता है दृष्ट्वा हाँ तो क्या होना चाहिए यहाँ दृष्ट्वा अधिकम एतत् दृष्ट्वा अधिकम एतत् दृष्ट्वा कोई शब्द नहीं है दृष्ट्वा है दृष्ट्वा अधिकम एतत् अधिकम एतत् देवतैकात्म्यम देवतैकात्म्यम सुजाता महोदय सुजाता गुजर देवता एकात्म्यम देवता एकात्म्यम ऐकात्म रक्तौषधि रक्तौषधि मैथिली भगिनी रक्त औषधिः रक्त औषधिः ओषधि रक्त रक्त ओषधि ओषधिः रक्त ओषधि देवतैकात्यं देवता देवता ऐकत्वम एकात्म्यम एकात्म्यम देवता एकात्म्यं सर एकात्म्यम महोत्सुक्यम महोदय रक्त प्लस औषधिः ओषधिः ओषधि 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 इत्युक्ते औषधि इत्युक्ते मेडिसिन् ओषधि इत्युक्ते औषधम इत्युक्ते मेडिसिन ओषधिः यस्मात् औषधम निर्मीयते That's also medicine ingredients. It's a medicinal plant, herbs like tulsi, coriander leaves, what we have in our family, in our house. It's oshadhi. And oshadhi is what is derived from oshadhi, herbs, plants. Oshadhi is raw material. Aushadam is a finished product. Finished product. Mahotsukyam. Mahotsukyam. वदतु ज्ञानंबाल महोदय महा औत्सुक्यम महा औत्सुक्यम कन्फ्यूषन् भवति महोदय कुत्र कन्फ्यूजन औत्सुक्यम we don't know the meaning of the words so confusion comes औत्सुक्यम is utkantha to do something, but he's very eager to do something, eagerness. Okay. उत्सुकस्य भावः उत्सुकस्य भावः औत्सुक्यं तद्धितान्त शब्दः अयम् औत्सुक्यम् उत्सुकता उत्सुकत्वम् कोविदे पठितवन्तः सर्वे खलु औषधमपि तदितान्त वा महोदय औषधमपि औषध अधिकम् अण औषधम् महोदय भवान् पुनः एकवारं
तद्दितान्त तदनन्तरं सन्नन्त सन्नन्तं सर्वं निजन्तं पुनः पाठयतु, पाठितव्यं कृपया पुनः पाठयतु पुनः। मम वीडियो सन्ति खलु तत्र तत् कृपया बहु पश्यन्तु वीडियो सम्यक् सन्ति महोदय। पठितवान् तद्धितः तद्धितान्तं वीडियोस् अस्ति महोदय मम सन्ति मम वीडियो तद्धितान्तानां वीडियो सन्ति, तर्हि निजन्तानां सन्ति, सन्नन्तानां सन्ति समीपे अस्ति। यूट्यूब् मध्ये। परन्तु लैव् क्लास् तदा परन्तु नास्ति। ये जनाः पुनः पुनः मां वदति अहं लैव् क्लासे आगन्तुं न शक्नोमि, अनेन अहं रेकार्डिङ्ग् अथवा मुद्रणानि पश्यामि, तर्हि किं करोमि वदतु। तर्हि मया एतद् असं चिन्तितव्यं यत् केनपि कालेन यदा अहं मम समयः अस्ति तस्मिन् समये एव वीडियो निर्मापयामि, अनेन यूट्यूब् मध्ये अपलोड् करोमि, सर्वे द्रष्टुं शक्नुवन्ति स्वस्य काले। अस्तु अस्तु, तर्हि इदानीम् एतावत् पर्यन्तं वयं सामान्यनियमान् दृष्टवन्तः। अवर्णात् एच् वर्णे परे वृद्धिः भवति अनयोः स्थाने, पूर्वपरयोः स्थाने। इदानीं केचन विशेषनियमान् पश्यामः। महोदय एकः सन्देहः। वस्तु वदतु। This when you are doing Padachedanam for Vritti Sandhi, how to know whether it should be a Aukaram in the Uttarapada Arambe Athava Okaram? So you have to first know the meaning. So if this is the Tadhitanta Shabda, it will mostly have a Vruddhi Adesha, Outkantyam. Astu. Utkanthasya bhavaha outkantham, utkantha, utkanthatvam. So it will always have a Vruddhi Adesha. Astu. Mahoday, you said the Utsukasya bhavaha Outsukyam, is it right? Utsukata, Utsukatvam. Okay, right. We have learned 3 forms, right? Yes. We have a junior Pushpa ji in Kartikeya Mahodaya. He constantly writes. Astu, tari prasamam visheshaniyamam pashyamah. Prasamam. Sutramasti upasargat riti dhato. Upasargat riti dhato. Dhato ka vibhakti? Saptami. Dhato saptami. Saptami. Atra upasargat panchami. पंचमी Riti. एकवचन Riti. Ekvachan. Riti. ऋति सप्तमी Riti Saptami. Rituhu Riti. केन कारणेन रीति इति दत्तमस्ति अत्र? धृति का रीति इस् द निमित्तमा सर धातौ इति विशेष्य भवति रीति इस् अ निमित्तं why we when Dhriti, that is Upasargat. That is just the sandhi. पूर्व निमित्तम् उपसर्गात् पर निमित्तं No. भक्ति what I am asking is why riti or rut? Please listen. तपरस् तत्कालस्य इति सूत्रं वयं पश्यामः, वयं दृष्टवन्तः खलु। यदा अवर्णः यदा अहं वदामि तर्हि अकारः अपि आगच्छति, आकारः अपि आगच्छति, तुत् आकारः अपि आगच्छति। परन्तु यदा अहं कोऽपि एकमेव वर्णं स्वीकर्तुम् इच्छामि तर्हि अहं तपर अथवा तकारस्य योजनं करोमि खलु। यदा ह्रस्व आकारः अस्ति चेत् दीर्घ आकारः अस्ति चेत् आत्। अत्र किं लिख्यते? रीति इत्युक्ते ह्रस्व ऋकारान्त धातु, दीर्घ ऋकारान्त न। उपसर्गात्, उपसर्ग कीदृश उपसर्ग? यस्मात् अन्ते अवर्ण अस्ति। अवर्ण इत्युक्ते ह्रस्व आकार अथवा दीर्घ आकार। तस्मात् अनन्तरं यदा ह्रस्व ऋकारादि धातु अस्ति, ह्रस्व ऋकारादि धातु, अनेन what could be the reason?
generally what should happen here? Gunam. हाँ, गुणं भवितुम् अर्हति अत्र। अकार अस्ति, इक् वर्ण अस्ति। अकारे परे यदा इक् वर्ण आगच्छति तर्हि गुणादेशः भवति। परन्तु अत्र यदा अकारे परे यथा उपसर्गात् परे यदा ह्रस्व ऋकारादि धातु अस्ति चेत् वृद्धिरादेशः भवति। अयं गुणादेशस्य अपवादः, गुणसन्धेः अपवादः। Although Rikara comes under the ik varna, so what should it happen? Akara plus ik varna, it should have a guna sandhi. But as a special case, here Akara plus hrasva rikaradi dhatu equal to vruddhi. कथम आगच्छति वयं पश्यामः। एकः उदाहरणं। उदाहरणम् आगच्छामि। आदौ तु सूत्रं किं वदति इति मया पाठितव्यं खलु। पृच्छति, पृच्छ धातु, प्र अधिकं पृच्छति, प्रार्च्छति, प्र अधिकं पृच्छति, प्रार्च्छति। अत्र ऋण इति तनादिगणस्य धातु अस्ति। प्र अधिकं ऋण प्रार्ड, अत्र कत प्रत्यय अस्ति। प्रार्त प्लस ऋण प्लस क्त, प्रार्त। परा प्लस ऋणाति, क्रयादिगणस्य धातु परार्णाति, परार्णाति। ध्यान से देखिए आप लोग। परा इति अपसर्ग, उपसर्ग एंडिंग विथ एन आकार और अवर्ण। ऋणाति इज ए क्रयादिगण से धातु, ऋण धातु, ऋ धातु प्लस ष्णा प्रत्यय, ऋणाति। पर प्लस आर, आर मीन्स वृद्धि। Had it been guna, it would have been ar. Par plus ar plus anati, pararnati. ध्यानेन पश्यन्तु सर्वे। Any upasarga ending with an avarna, it can be hrasva or a dirgha. Upasarga, first condition upasarga, second condition ending with akara or akara, followed by hrasva rakaradi dhatu. Okay, it will always be some dhatu rupa or tiganta padam. It will not be a mool dhatu. Always be a tiganta padam. अत्र रुच्छति इति तिगन्धम् अस्ति। तस्मात् पूर्वं यदा अहं प्र इति उपसर्ग योजयामि चेत् प्रार्च्छति इति भवति। किं महोदय अर्थः? पृच्छति इत्युक्ते दीयते, ददाति। तथापि अहम् एकवारं पश्यामि। Mahoday, everyone is taking notes. I am not taking any notes. No. I will be sending the notes. You don't have to. You just listen in the class. What is being Rise, get up or move. Richati means like that. Go, move. To go. Rise, like that. Movement it shows, Richati. Word comes in Bhagavad Gita. It comes quite a few times in Bhagavad Gita. Okay. So now everyone understand now? Having some movement, some sort of movement. Or gacchati. Yes. So this
विशेष नियमः is understood by everyone. Yes, sir. आम् Understood. अवर्णात् उपसर्ग अस्ति अवर्णात् अनन्तरं. So ending with an avarna. Avarna means either hasva or dirgha akara. Then followed by hasva rakaradi dhatu. Or to be specific, hasva rakaradi tiganta padam. Mahodaya, so in the upasargas that nis, those they will not get this. No. Only akara ending. Pra, Na? para, Pra, para, ava, apa, upa. sam, anu, ava. हाँ, ava, Anu, api na. anu भी ना. गंतम पदम कौन सा है, मुझे नहीं समझा। वो तिगंतम अभी बोले ना। ये मैंने देखिए यहाँ पर लिखा है, रुच्छ नहीं लिखा है, यहाँ पर मैंने रुच्छति लिखा है। हाँ, तो ये जब हम लोग तिगंत कंप्लीट कर लेंगे, जैसे भू धातु बोल उसको तो धातु हो गया और भवती उसका तिगंत पदम हो गया। ओके। सिमिलरली यहाँ पर रुच्छति है, वो उसका तिगंत पदम है, प्रथम पुरुष एक वचन। उसके आगे हम लोग हाँ यदि उपसर्ग लगाएंगे, प्र उपसर्ग लगाएंगे, तो गुण होने के जगह पर उसका वृद्धि आदेश होगा, प्रार्च्छति होगा। ये सब औपदेशिक धातु के लिए है। औपदेशिक धातु, ऋकारादि, ह्रस्व ऋकारादि धातु। ठीक है। नाउ देयर इज वन मोर सूत्र टू दिस exception. Okay. This is an exception, but this one more exception to this exception. उस सूत्रस्य नाम अस्ति वा सुप्या पीशलेः। सुपि, सुपि इत्युक्ते नाम धातु। यदा कोऽपि प्रातिपदिकम् अस्ति, तेन सह यदा वयं कोऽपि सनादिप्रत्ययस्य योजनं कुर्मः, तर्हि सर्वदा नूतनस्य धातोः निर्माणं भवति। यथा पुत्र इति प्रातिपदिकं, क्यच इति प्रत्यय, सनादि प्रत्यय। That means आत्मानम् इच्छति, one who wants for himself. पुत्रम आत्मानः इच्छति, so पुत्रीयति, पुत्रीय will be the new dhatu and putriyati will be the pratham purush ekvachan. So this putriyati is not an aupadeshik dhatu. It is a nama dhatu. It has been derived from a pratipadikam. Similarly, rishabhiyati, rishabham atmanam ichchati, one who wants ox for himself, maybe for plowing. So rishabha plus kyach, rishabhiyati. Okay, this sort of dhatus having starting with rakara have an optional vruddhi. In one paksha it is a guna, and optional it is a vruddhi. So pra plus rishabhiyati, prarshabhiyati as well as prarshabhiyati. The first one is guna and the other one is vritti. Guna is the default adesha, but va supya pishalehe, apishalehe is a vaiyakarana. He has coined some sutras. So according to him, when there is a sup dhatu or nam dhatu, it should have a vruddhi. So Panini has also kept his also sutras himself, that yes, you can do vruddhi as per the apishale. But according to my fundamental, my theory, it should be guna. But as he has already said vruddhi, so both were in existence at the time. So both are correct. You can use this or you can use this. Mahoday, can you please repeat? I just... Va supya pishalehe iti sutram. So this is a most is the dhatu
This is upasarga dhriti dhato is the vishesha niyama, first exception to the vruddhi rechi. Okay, utsarga sutram is vruddhi rechi. Tasya अपवाद सूत्रमस्ति उपसर्गात् रति धातो. ओके, ऋकारादि धातोः यदा अस्ति तस्मात् पूर्वं यदा अवर्ण अंगस्य यदा अवर्ण अन्त अकारान्त धातु अस्ति, अवर्णान्त धातु अस्ति, तस्य वृद्धिरादेशः भवति, सर्वदा वृद्धिरादेशः भवति. But now when Apishale has coined some sutras that if the dhatu is a nam dhatu, which means it has been derived by adding a sanadi pratyaya to a pratipadikam, just as I explained, putriyati, rishabhiyati, so it will be an optional vruddhi, but guna will always be there. It's Upasarga only, Mahodaya. Yes, upasarga only, but dhatu will change. Avarnat upasargat, parantu dhatu is nam dhatu here, but it should also be rakaradi nam dhatu. If it is a nam dhatu, the vruddhi is optional. If it is an original dhatu or an aupadeshik dhatu, the vruddhi is compulsory. Okay, औपदेशिक धातु अस्ति चेत् वृद्धि कंपल्सरी, औपदेशिक नास्ति अथवा सुपि धातु अस्ति, नाम धातु अस्ति, तर्हि वृद्धिः विकल्पेन भवति. महोदय, तत्र मम विवक्षा अस्ति वा? हाँ, मम विवक्षा अस्ति, परन्तु करणीया. Means the If an exam, it is a question comes in an exam, you have to write both the rupam. That's all. dhatu, then the vruddhi is compulsory. If it is atideshika dhatu, not atideshik, nam dhatu. Nam dhatu, sir, but okay, nam dhatu. Correct. Nam dhatu. It has been derived from a pratipadikam. Then that is also atideshik. It is, see, it is atideshik. It is also atideshik, but atideshik is a nijant also is an atideshik. Sannant is also atideshik dhatu. But we cannot say sannanta and nijanta as a vasupapishale. It cannot come. That is why it has been nam dhatu only. Supi. महोदय, तपर करणम मुझे एक बार नहीं समझा. आप जरा अपना वीडियो ठीक करेंगे, मुझे दिखाई नहीं था आपको. हाँ, अभी दिखता है? हाँ. अब देखिए, तपर करने का मतलब क्या, मैं उनको जरा हिंदी में समझाता हूँ. जो ठीक है, कोई प्रॉब्लम नहीं है. तो हम लोग जैसे अवर्ण लेते हैं, ठीक है. अवर्ण का मतलब क्या होता है? आकार भी, ह्रस्व आकार भी होता है, आकार भी होता है और प्लुत भी होता है. उसके सभी सारे अनुनासिक सभी वर्ण आ जाते हैं, ठीक है. लेकिन मुझे सिर्फ ह्रस्व आकार ही लेना है या दीर्घ आकार ही लेना है, तो मैं इसको क्या करूंगा? उसके लिए मुझे कुछ तो करना पड़ेगा. तो पाणिनि ने इसका एक रूल दिया है, तपरस तत्कालस्य सूत्र है. तो जो तपर करते हैं उसको वही काल का ज्ञान करवाता है. जैसे मुझे ह्रस्व का ज्ञान करना है, तो ह्रस्व आकार के बाद में मैं त लगाऊंगा, तो अत हो गया. रकार के बाद लगाऊंगा तो रुत हो गया. ह्रस्व इकार के बाद में लगाऊंगा तो इत हो गया. जैसे हम लोग इदी तो नुम धातु हम लोग करते हैं, तो इत है वो कैसा है? वो तपर किया हुआ इत है, दीर्घ इकारांत नहीं है, सिर्फ ह्रस्व इकारांत धातु होगा, तभी उसमें नुमागम होगा, है ना. तो इसीलिए उसको तपर करते हैं कि मुझे यदि एक पर्टिकुलर चाहिए, ह्रस्व या दीर्घ चाहिए, तो उसके जगह पर मैं वो आ या अ ई आ जो भी है मैं लेकर के उसको त लगा दूंगा, तो वो एक पर्टिकुलर स्वर को ही बताएगा, ह्रस्व या दीर्घ. तो उदित वगैरह ये भी
इसमें नहीं आएगा, वृद्धि नहीं। में कोई भी आपका वो प्लुत स्वर नहीं आएगा। ओके। तो प्लुत प्रगृह्य अचि नित्यम से उसकी प्रकृति प्रकृति भाव संज्ञा होती है, तो उसमें वृद्धि नहीं आएगी और इसमें कोई भी संधि नहीं होगी। ओके। समझ में आया हमारा आपको? प्रश्न था इसमें कि आपका ये जो आपने जो ये सूत्र बोला उसमें आत है, आत। आत मतलब अवर्णात। अब राम शब्द लेंगे, राम अकारांत शब्द है, उसकी पंचमी रामात है। तो वहां पे तपर नहीं हो रहा है मतलब? नहीं, वहां तपर नहीं हो रहा है। अच्छा, तपर धन्यवाद। होता तो आत के बाद में तपर उसके रूप चलते, जैसे आतात हो जाता हाँ जी। है ना। ये समझ में आया अभी आपको ये नियम? आमा। हाँ फर्स्ट महोदय। एक्सेप्शन उपसर्गात् अवर्णात् यदि अस्ति तस्मादनन्तरम् औपदेशिक ऋकारादि धातु अस्ति, ह्रस्व ऋकारादि धातु सर्वदा वृद्धि आदेश भवति। तस्य एक्सेप्शन अस्ति उपसर्ग अस्ति अवर्णान्त अस्ति सुपि धातु अस्ति, विकल्पेन वृद्धि भवति, एकपक्षे गुणादेश भवति। अवगच्छन्ति वा? हाँ महोदय। अत्र पश्यतु, प्र प्लस ऋषभीयति, प्रार्षभीयति वृद्धि, पर्षभीयति गुण। एक पक्षे गुण भवति, अन्यस्मिन् पक्षे वृद्धि भवति। ऋषभीयति इसलिए ऋषभम आत्मानम इच्छति, वन हु वांट्स ऑक्स फॉर हिमसेल्फ। ऋषभ प्लस क्यच सनादि प्रत्यय। प्र प्लस लृकार्यति, one who wants a lृकार for himself. He doesn't have a lृकार, so lृकार्यति। प्राल्कार्यति and pralkaryati. When there is a lakara, l, or as we say swara lrakara and rakara, when there is a guna, it will be a ar and al. When there is a vruddhi, it will be ar and al. So pralkariyati and prarshabhiyati. प्रथम है वो वृद्धि होगा और दूसरा है तो गुणा, ऐसा है क्या? हाँ, पहले गुण होगा, बाद में वृद्धि, विकल्प से वृद्धि होगी। बाय डिफॉल्ट इसका गुण नहीं, ही करना है। मेरा समझ है कि प्रालकार्यति वृद्धि है क्या? नहीं, और प्रालकार्य वृद्धि है, क्योंकि हम लोग अभी वृद्धि संधि का हाँ, हिसाब अभी देख रहे हैं ये, तो हाँ, उसी के लिए मैंने पहले वृद्धि को रखा है। हाँ, लेकिन ये यदि वो ये ऋषभीय थी, वो क्या है, शुभ धातु है, तो ये ऑप्शनल है वृद्धि। मूल आएगा आपका गुण वाला, तो प्रर्षभीयति मूल आएगा और ऑप्शनल में आएगा प्रार्षभीयति। ओके। अवगच्छन्ति वा सर्वे? शंका अस्ति वा? न महोदय। इदानीं विशेषनियमः द्वितीयम्। एति एधि एधते एति एधति ऊठसु, दिस इज अ सूत्रम 6189। इण गतो धातु अस्ति, एध धातु अस्ति, दिस इज द पदच्छेद एति एधति ऊठसु। ऊठ is an adesha given to vah dhatu under special circumstances. Vahati. So, uthati, uhati dhatu. It is an adesha and under circumstances. So, आत इत्यस्य अनुवृत्ति, आत मतलब अकार अवर्णात अनंतरम यदा एति एधते ऊठसु
एति एधते एंड उठ इति धातवः अस्ति तर्हि वृद्धिरादेशः भवति. So why eti? Dhatu is in gato dhatu, e dhatu. What are the eti, itah, yanti? It is a rupam. Udeti, uditah, udyanti. Eti, itah, yanti. Eti, eshi, and emi. These are three rupas starting with ekara. Also the dhatu is in gatau, ikara, ikaradi dhatu. But the eshi, eti, eshi, and emi, when the pra or akara avarnat upasargad edat agachati, in that case it will be vruddhi only. So, atra pashyantu. पर पूर्व वर्ण अकार अथवा आकार एजादि इण अथवा एध. माइंड दैट एजादि इणगत इण धातु का मैंने आपको रूप बताया, एति इतः यंति ऐसा रूप आएगा. तो एति, एशी और एमी में ही एकार आता है इणगतों में. तो इसीलिए इन धातु का एति करके वहां स्पेशल मेंशन किया हुआ है. इण और एध में ऐकार आएगा. ये पररूप संधि हम लोग बाद में पढ़ेंगे, इसका अपवाद है. अकार के बाद यदा एकार अथवा ओकार आता है तो पररूप आदेश होता है, बट वो पररूप का ये अपवाद है. बोरिंग हो रहा है क्या? नहीं नहीं अवगन्तुं शक्नुवन्ति वा खलु? थोड़ा सा Sometimes समझ नहीं आ रहा है. थोड़ा गोल गोल हो रहा है. गोल गोल घूम रहे हैं लिटरली. आई मीन नहीं, ऊठ I का have no मतलब idea. see you in this case you have to just remember these dhatu rupas, that's all. इसमें और कुछ नहीं है. Even after that there are some sutras will having, they have just specified the name of the particular dhatus, name of the particular words which have an vruddhi. That's all. You have to remember these words. So in the in gato dhatu, rupa, eti, eshi, and emi, if it is preceded by an upasarga having an akara, avarnant, so this will be have a vruddhi adesh in case of a guna adesha. So also Mahodaya, earlier we saw this upasargah akara akara antam tasmin asti, and uttarapade rikarah asti chet, that was the one. This is a second condition, is it? This for is the second condition, yes. But in the table, This is only for two dhatus and one who is a, this is a special adesha given to the vah u dhatu, vah dhatu, vahati. but in the second, in this exception, purvarna, a plus a, it should be a upasarga also, no? Yeah, it's upasarga. उपसर्गात का अनुवृत्ति चल रहा है. उपसर्गात ऋति धातु से हम लोग उपसर्गात का अनुवृत्ति ले रहे हैं. In the previous table you have mentioned upasarga. हाँ. Here you have mentioned upasarga here. In the It's table. always no upasarga deva. Yeah, that's what it is. Actually, that's, if you add upasarga, it will be clear picture, sir. Indeed, yeah. I mean, that's what I'm feeling. पुनरेकवारं वदतु महोदय. I don't understand. तो इतस्मिन् अत्र केवलम् उपसर्ग इति नास्ति, अवर्णात् एव वयं स्वीकुर्मः खलु. So if an avarna, akara or akara, is followed by two dhatus, in as well as edha, edhate dhatu, and there is a special adesha called ut, which is given to vah dhatu, vahati. मुझे आपने एशी का भी कुछ बोला था ना? हाँ, मैं वही आ रहा हूँ. ये एति हम लोग करते हैं. एति, एशी और एमी, ये तीन रूप आता है प्रथम पुरुष में,
मध्यम पुरुष में और उत्तम पुरुष एक वचन में। धातु कौन सी है? इणगतो धातु, ई से शुरू होती है, लेकिन उसका रूप कैसे आता है? एति, एशी और एमी। तो एकार आदि कौन सी है? ये तीन रूप ही है एकार आदि इन गतों में। और एधते में तो जो है वो है ही है, एधते, एधंते, एधसे, एधसे, सभी में एकार आते हैं। तो वो दो धातु, और उसके आगे अवर्ण। एधते आत्मनेपदी है ना? हाँ, No, here point is एधती लिखा है आपने। नहीं, एधति लिखा है, उसका कारण है हाँ जब हम लोग जैसे हम लोग वर्ण को बताते हैं तो क्या हाँ बोलते हैं? कार और रेफ, ठीक है? हाँ हाँ अकार है, हाँ चकार है, रकार है और रेफ है। हम्म, और जब धातु को बताते हैं तो उसमें दो और प्रत्यय लगते हैं, इक क्षितिपो करके। इक और क्षितिप प्रत्यय लगते हैं, हम्म, इक और क्षितिप। तो हम लोग इसको क्षितिप प्रत्यय से दिखा रहे हैं। ओके, धातु को एद धातु है और क्षितिप प्रत्यय है, तो एधति हो गया। एधति खाली उसको दिखाने के लिए है कि ये एद धातु है। हाँ जैसे हम लोग चकार है, ककार है बोलते हैं ना, हाँ अब धातु को निर्देश करने के लिए हम लोग को ये इक क्षितिपो करके, जो इक और क्षितिप जो है वो दोनों यूज करना पड़ेगा। महोदय, प्र अधिकम एदति इत्युक्ते? एधते, तो आप अब देखिए, अभी आएगा वो। अस्तु। प्र अधिकम एधति, एधते, सॉरी एधति लिखा है मैंने, एधते होगा। ओ प्रैर्दते, प्रैधते। प्रैधते। तो अकार है, उपसर्ग है, अकार आदि, अकारांत उपसर्ग है। गुण आदेशः तत्र। हाँ, अत्र पूर्व पररूपादेश भवितुमर्हति, अत्र पररूप संधि, बट इसको बांध करके उसको वृद्धि आदेश किया है। ओनली टू धातुस एंड वन स्पेशल आदेश, पृष्ठ एंड ऊह, पृष्ठौह। सो दिस यू जस्ट रिमेंबर दिस। और स्पेशल सर्कमस्टांसिस है, हायर ग्रामर का विषय है। पृष्ठ एंड ऊह, ऊह इज हियर टू वह धातु, देयर इज अ आदेश गिवन। ऊहते। हाँ, अब उहाम करोति, उहाम का मतलब होता है एक आपको एक गैस वर्क करना, ये वो उहते नहीं है, ये ऊठ है, ऊठ। ठीक है, अब उप और एति, उपैति। प्र प्लस एधते, प्रैधते। पृष्ठ और ऊह, पृष्ठौह। ये अकार के बाद इक वर्ण है, तो गुण होना चाहिए, उसको गुणापवाद करके बांध करके उसको वृद्धि आदेश किया। थोड़ा कंफ्यूजन है, आप शांति से पढ़ेंगे तो शांति से आप एक बार और आप देखिए, ठीक है? आपको पूर्व वर्ण देना, आपको धातु दो ही देखनी है। एजादी, एजादी रूप, जो इण धातु का एजादी रूप, एति, एशी और एमी, तीन रूप देखने हैं। उसके पहले यदि कोई अवर्णात उपसर्ग है या खाली कोई अवर्ण है, उसको वृद्धि आदेश करना है। समझ रहे हैं? आम् आं महोदय। इदानीम् अवगतम्। इदानीं पुनः एकवारं सप्ताहे पश्यन्तु, पुनः एकवारं पश्यन्तु। सी, दिस इज वृद्धि अपवाद का तो तीन चार अभी अपवाद है। यदि हम लोग पररूप संधि करेंगे तो उसके और भी ज्यादा अपवाद हैं। तो what we had done in the previous classes or in the previous basic classes, we are just
gone from the top level without touching the Apvad Sutram. Now we are going as per the Panini. थोड़ा डिफिकल्टी लगेगा, मुझे भी लगा था, तो गिव योर सम टाइम, सब आ जाएगा. You have to just remember these dhatus and the names. But this one will not be for other dhatus, some other dhatu, which No. original form itself is EA also, it will not happen. No. Only it is E to A हो गया इसलिए. Okay. हाँ, E to A हो गया, वो एक धातु है, और सिर्फ एधते का जो एध धातु है, वो एकारादि धातु है, वो एधते धातु है, वही इसमें आएगा. उस दूसरे कोई यदि धातु है तो वो नहीं आएंगे. Only the supi dhatus. No, सुपी धातु यहाँ नहीं है. सुपी धातु यहाँ कंफ्यूज मत Only करिए. these two. Only these two, and one is the uha, ut adesha. Okay. What is the relationship between, you said Vutha, but then here it is Vuha. Then So the one particular dhatu is vaha, vahati. yes, sir. Yes, I have heard. Vahati, sometimes it gets an utha adesha. Okay. So in the utha, thakara is its sanyaka. Yeah. So Lopa. u iti avasheshyate. So uha api agacchati kasmat karanat. So this is an advanced grammar. So for this time being, rather going into that discussion, we'll focusing on this particular एक जो है संज्ञा है, उसी को आप याद कर लीजिए. That is why it is called in the Vahati, you get Vodaha. हाँ, हाँ. Yes. Okay. This is Who has samprasaranam. This is samprasaranam. Opposite. Samprasaranam. Vakaram becoming Ukaram. yeah, samprasaranam. Yeah, the opposite. Mahodaya, this has got nothing to do with that Tanadi Gana, I think, no? Uhu. No. Vikarana, that is a Vikarana Pratyaya. This is a Vikarana Pratyaya. This is a particular Vah dhatoh ut adesha bhavati. When you have a chamakam, we have a similar sort of I don't really recollect particularly, but just have the chame, then this type of I want this. Vajaschame, Prasavaschame, हाँ, अत्र पश्यतु आगमिष्यति सर्वे शब्दाः आगमिष्यन्ति अत्र. इदानीं one more vartikam, that thing avagatam, ingato and edate and Yes, udha. no problem. Now another vartikam, prat. So now it going or specific. Pra upasarga only. Only pra upasargat ete shabdaha. Adau pra upasarga following by these shabdas. Uha, udha, udhi. Then adesha will be au. Pra plus esha, eshya. Adesha will be ai. These 5 words only. And preceded by pra upasarga. It is getting all smaller and smaller. Very specific applications. So you have to just remember. Kevalam pra. Magap karaniyam. Kanthasti karo. Pra. Mahodaya, here it is prat. Here also taparakarana comes. Which one? Prat. Prat is Yes, tasya panchami. Vibhakti. Pra ityasya panchami. Prat. Okay. So pra upasarga tasmat anantaram ye shabdaha bhavitum arhati. Uha, udha, udhi and esha, eshya. Then adesha will be when it is followed by uha, udha, udhi, au. So pra plus uha, prauhaha. Pra plus udhaha, praudhaha. Pra plus udhi,
praudhihi. Uha, here uha means to guess. To guess very good, to make a very good guess or a calculative guess is called prauhaha. Udha means experienced or aged, praudhaha. Pragata audhaha, praudhaha. Similarly, audhi is showing off the experience, even if he is not experienced, but show off, showmanship. English word proud comes from this, is it? It's not proud, it's proud. Here, prouder means oldest love. But what is Oldest, there for a long experienced. time? Experience. Experienced. It is not a proud. But praudha is experienced, but praudhi is one who tries to be experienced or shows to be experienced. He's not actually an experienced person, but he shows to be an experience. So Esha and Aishya means some sort of servants, one who runs errands. Pra adhikam Esha, Praisha, pra adhikam Aishya, Praishya. So just remember these 5 words. Pra, Oha, Uda. What is the meaning of the Vuda, sir? Vuda and Asia? Praudha is little bit experienced. No, Vuda. Udha is experienced. Okay. Pra is Aged. pragatam experience, more experienced. Yeah, you're right. And then Experience or age-wise, a little bit aged, if you say. Asia, sir? Asia is servant. Okay. So these 5 words preceded by pra. It will have a Vruddhi Sangi. Pra plus Asia and Asia, they are normal vriddhi only, no, sir. Pra. No, it is not normal Vruddhi. It is an Pararupa Sandhi. If you remember Pararupa Adesha. Yeah. The Upasarga Pararupa Madhya. Sandhi. Yes, sir. So, Same thing. so Ye and Pararupa O asti Badhitva cheta. Vruddhi So, Sandhehe Adesha. okay. Pararupa. It should be Pra plus Asia, Presha it should be. Presha, but Praisha. Yeah. So this is special sutra, Vartikam. Another Vartikam comes Swa Shabdat. So first Shabda will be Swa. And then following by Ir and Irini Shabda. Ir and Irini. Then Purva Parayoho Guna Badhitva Vruddhi Sandhi Bhavati. Swa Shabdat. So getting more and more specific. Swa Shabda following by 2 Shabdas, Ir and Irini. Okay? Swat इत्युक्ते स्व इत्य शब्दस्य पंचमी स्वात्. Ir, Irini. Irini माने द्विवचने. Ir and Irini शब्दे पूर्वपरयोः गुणबाधित्वा वृद्धि भवति. स्वैरिणी and स्वैरः. Swairaha, Swairini. हाँ. तत्र पश्यन्तु. स्वः, Ir, स्वैरः, स्वैरिणी. One who does the functions as per his own wish. He or she doesn't listen to what other people says, but does according to his or her own wish. Swairaha, Swairini. Then one special word, Aksha Uhini. Akshauhini. That in war the number, no, sir? This is a number of formation of army. There are 4, at that time there are 4 types of army components were there: elephants, a number of horses, number of chariots, and infantry. So this total number of, particular number of maybe say 10,000 infantry, 5,000
maybe 500 horses, 200 elephants, and 100 chariots, maybe consisting of one uhini. So महाभारत अक्षौहिणी, में है ना, महाभारत में महाभारत में कौरवों के पास 11 अक्षौहिणी सेना थी, और पांडवों के पास 7 या 8 अक्षौहिणी सेना थी. हम्म, So only uhini shabda and aksha, only this combination, then akshauhini. There is no other deviation. So you have to just remember this thing, akshauhini. But sir, in the Akshavani, Swa is not there, na, sir. No, swa is gone. This is the new Vartikam. Akshad uhinyam upasankyanam. Oh my God. Okay. This is a new Vartikam. Right, right. Okay, You are okay, okay. still there. Oh, Akshad uhinyam Sir, why upasankyanam. Natvam has come, sir, in Akshavani? Now aksha shakara murdhanya shakara asti khalu. मूर्धन्य Murdanya शकार अस्ति, रेफ अस्ति, रकार अस्ति, निमित्तः अस्ति, निमित्तमस्ति तत्. निमित्तम अस्ति. Ah, What it's- her question Nakara is here, hai. it is nakara asti. Why here I have changed it to uhini nakara? It is because these are combined. Previously there were two different words. I am combining these two. So this murdhanya shakara is affecting the anatvam here. Sahaya va allows natvam. हाँ. आठ कुप वांग्युम ना वांगनुम अपि वाय. So these are the Sanyutakshara also determines the anakaram, right? yeah. Oh. Aksha and uhini. Akshauhini. Swa adhikam iraha. Swairaha. It should be an guna sandhi, but it is an exception, making an vriddhi sandhi. Swairaha. Similarly, swairini. And rit shabda, tritiya samase. Sukha adhikam rutah, sukhartah. Your voice Dukha. has gone down suddenly. Why? Not able to hear? We are able to Now it hear, is- slight now bend it is down Now slightly. it's okay, Mahan. Now it is okay. Sukha adhikam rutah, sukhartah. Dukha adhikam rutah, dukkhartah. This is only happening in the tritiya samasa. But here, Sukha and Dukkha, that is not coming under that Upasarga. No, Then no, that- these are special words only. Special. They have a different sutra altogether. Mahadev, the takara should be the fourth one, right? Why is it Which one? Dukkharta? Dukkharta. The takara should be the fourth one, right? No, dukkham is only this third, not fourth. I didn't get you. It is not tha, it is ta. No, no, Mrudhu Vyanjanam or Triti- Karkash Vyanjanam. Ruta tasya vruddhi bhrutva art iti bhavati. Ruta rakarasya vruddhi ar iti. So dukkha ar and ta. Dukkharta. Now the words following are remaining constant. Runam remaining constant, preceded by this particular set of words. Runam remains constant. Okay. So pra plus runam, praranam. Vatsatara plus runam, vatsatararanam. Vatsatara means 1-year-old calf. Vatsatara, 1-year-old calf. Maybe someone has taken a loan to buy one, or
someone has been taken a loan, the loan of a cow, that particularly vatsa, 1-year-old calf, as a loan from someone. So vatsa tararanam, kambala plus ranam, kambalaranam. I loaned a blanket from someone. Vasana plus runam, vasanaranam, clothes, as a loan from someone. Dasha plus runam, dasharanam, maybe 10 rupees or 10 things as a loan from someone. Runa plus runam, someone has taken a loan to repay another loan, like many are doing, credit cards. So Bank people one must know this. so one credit card is paying and is paying from another credit card, so another gets 30-40 days more. So it's like that. So taking one runam to give another, clarify another runam. वत्सर तो का अर्थ क्या बोले? वत्सर वत्स तरह का मतलब होता है 1 साल का बछड़ा, हाँ हाँ एक 1-year-old calf. वसना ओके इत्युक्ते ना Cloth. वत्सर Vasana is clothes. So this is a वस्त्र Vartika एव Sutra. क्लोथिंग Vasana is clothes. Samudravasane Devi, we are telling. So this is the Vartikam pra Vatsatara Kambala Vasana Dasharanam Rune. महोदय तत्र जी। ऋण अधिकं ऋणं वा महोदय क्षम्यताम् ऋणम ऋण प्लस ऋण ऋण प्लस ऋणम हाँ, ऋणारणम ऋणारणम् and dukkha will be dukkartha will be ना ह्रस्व वा दुःखार्थ महोदय ह्रस्व उकारं वा दीर्घं वा मम कृते कदाचित ना ह्रस्व चाहिए Dukha. पक्का Dukha. So spelling mistake is there, sir. छोटा सा is rasva. ओके दुख दुखार्थ दोनों भी ह्रस्व है ठीक है सम्यक प्रवत्सतर कंबल वसन दशारणानाम ऋणे ऋण शब्द परे अस्ति चेत तस्मात् पूर्वं प्रवत्सतर कंबल वसन दश ऋणम. So this is a Vartikam. चेत् किं भवति महोदय? प्रवत्सर कम्बल वसन दशरणं कृणे वृद्धिः भवति. Vartik वृद्धि भवति. वृद्धि is the carry forward. Okay. So little bit of abhyasa and we'll samapayamaha. Upa plus richati. Sujata ji. उपैच्छति. इतनी बार तो समझा है. उप प्लस रिच्छति. रकारादि धातु है. उपार्छति. ओके सॉरी. प्र प्लस उह. कार्तिकेय महोदय भवान सर्वदा सर्वत्र लिखितम् अस्ति. प्र प्लस उह. प्र प्लस उह. ना हाँ अरे उनको बोलने दीजिए. प्लस उह प्रौह वृद्धि भवति खलु.
because अस्तु विश्व अधिकम ऊहः because of this rule, quoted Jojo, Vishwa, मैथिली जी विश्व अधिकम ऊहः विश्वौहः वेग अधिकम वृतः प्राजक्ता जी वेगार्थः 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 इट मीन्स वेगेन ऋतः ऋतः वेगेन ऋतः वसन अधिकम ऋणम समर्थ महोदय वसन अधिकं ऋणं वसनारणं उत्तमम् वसनारणं वसनारणम वसनारणम प्र प्लस ऋषभीयति लक्ष्मी महोदय एस लक्ष्मी महोदय प्र प्लस ऋषभीयति प्रार्षभीयति उभय पक्षे बोथ इज अलाउड सर। हाँ बोथ इज अलाउड तो दोनों ही एग्जाम में दोनों ही लिखना पड़ेगा प्रश और अर्र एंड आर दोनों अलाउड। हाँ तो रूप बोलिए दोनों पर्षयति पर्षभीयति पर्षभीयति प्रर्षभीयति प्रार्षभीयति उप अधिकम लकारीयति प्राजक्ता जी उपालकारियति उपालकारियति पद्मावली जी अक्ष अधिकम ऊहिनी अक्षौहिणी अक्षौहिणी प्र अधिकम एष्यः उमा एच महोदय प्र अधिकम एष्यः प्रैष्यः उत्तमम् शैला रामचंद्रन महोदय महोदय प्र अधिकम ऋणम प्रार्णम प्रारणम उत्तमम् कंबल अधिकम ऋणम मधु A34 मधु A34 ज्ञानम्बाल महोदय अस्ति वा प्र कंबलारणम प्र अधिकम एषः प्रैषः उत्तमम् अन्यान् आह्वयामि नागम्मा महोदय वक्तुम् इच्छति वा नागम्मा महोदय अस्तु सोमशेखर महोदय आम् महोदय प्र अधिकम एषः प्र अधिकम् एष्यः प्रैष्यः प्रैषः आम् प्रैष्यः प्र अधिकम ऊढः सुजाता जी प्र अधिकम ऊढः प्रौढः प्रौढः सुख अधिकम मृतः सुधा जी सुखार्थः सुखार्थः उत्तमम् संधिं विभजत अक्षौहिणी कृष्णप्रिया जी क्षौहिणी संधिं विभजत अक्ष अधिकम ऊहिणी ऊहिनी उत्तम अक्षौहिणी उपार्षभीयति उपार्ष मैथिली जी शक्नोमि महोदय उप उप ऋषभीयति उप ऋषभीयति उपार्षभीयति कीदृशम् अयं धातुः that is धातुः na so what is the original form that is गुणसन्धि but गुणसन्धि किं भवति किं महोदय
This is an optional form, right? नाम धातु अस्ति चेत् then what is the पक्षे किं भवति? उपसर्ग गुण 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 तस्य रूपं किम्? उपसर्ग नाम धातु उपर्शिवे उपर्शभीयति उपर्शभीयति Oh, pa instead of pa, hrasva karaka. हाँ R we are making R उपर्शभीयति प्रैधे प्राजक्ता जी प्रैधे अनम्यूट भवतु प्रएधे वैरिणी हाँ स्वैरिणी हाँ लक्ष्मी जी भगनु स्वैरिणी स्वैरिणी संधिं विभजतु स्व अधिकम् इरिणि स्व अधिकम् इरिणि स्वैरिणी काम समर्थ द्वितीयौहः स्व प्लस ईरिणी ना सर नॉट स्व ईरिणी प्लस ईरिणी दीर्घम ना दीर्घ yes but it was told as haswa pronounced as haswa that is why I said स्व प्लस ईरिणी yes द्वितीयौहः महोदय द्वितीयौहः द्वितीय प्लस ऊहः द्वितीयौहः उत्तमम् धन्यवादः महोदय पद्मावली भगिनी प्रैष्यः प्र प्लस एष्यः प्र प्लस एष्यः इदानीं सुधा भगिनी ऋणार्णम् ऋण ऋणम् ऋण अधिकं ऋणम् अधिकं ऋण अधिकं ऋणम् उत्तमम् धन्यवादः उमा महोदय कम्बलार्णम् कम्बल अधिक ऋणम् अन्य कोऽपि मा वदतु कृपया कम्बल अधिकं ऋणम् कम्बलार्णम् प्रार्णम् छायाजी प्रार्णम् आं महोदय प्र प्लस ऋणं प्रार्णम् उत्तमं प्र प्लस ऋणं प्रार्णम् प्राजक्ता जी वसनार्णम् वसन अधिकं ऋणम् वसन अधिकं ऋणम् वत्सतरार्णम् अहं वदामि वा सुजाता जी वदतु वत्सतर ऋणं वत्सतर वत्सतर ऋणम् ऋणम् दशार्णः दशार्णः अहं वदामि वा महोदय कः वदति कृष्णप्रिया जी वदतु दशार्णः दश अधिकं ऋणं ऋणः ऋणः दश अधिकं ऋणः उत्तमम् तर्हि सर्वे अवगन्तुं शक्नुवन्ति इति मन्ये वृद्धिसन्धिः किञ्चित् क्लिष्टः काचित् क्लिष्टः अस्ति चिन्ता मास्तु पुनः एकवारं वीडियो पश्यन्तु तथापि कापि शङ्का अस्ति चेत् आगामिवर्गे मां पृच्छतु चिन्ता मास्तु अस्तु तर्हि वयम् अद्य वर्गं समापयामः शङ्का अस्ति वा